శ్రీ రుద్రచండీ స్తోత్రం ధ్యానం రక్తవర్ణ మహాదేవి లసచంద్ర విభూషితాం పట్టవస్త్ర పరిధానాం స్వర్ణాలంకారభూషితాం వరాభయకరాం దేవి ముండమాలా విభూషితాం కోటిచంద్ర సమాసీనాం వదనైః శోభితాం పరాం करालवदनां देवीं किञ्चिजिह्नां च लोलितां स्वर्णवर्ण महादेव हृदयोपरि संस्थिताम् अक्षमालाधरां देवी जपकर्मसमाहितां वाञ्छितार्थप्रदायिनीं रुद्रचण्डीमहं भजे। श्रीशङ्कर उवाच चण्डिका हृदयं यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। घोरचण्डी महाचण्डी चण्डमुण्डविखण्डिनी चतुर्वक्त्रा महावीर्या महादेव विभूषिता रक्तदन्ता वरारोहा महिषासुरमर्दिनी तारिणी जन्नी दुर्गा चण्डिका चण्डविक्रमा गृह्णकाली जगद्धात्री चण्डी च यामलोद्भवा श्मशानवासिनी देवी घोरचण्डी भयानका शिवा घोरा रुद्रचण्डी महेशा गणभूषिता जाह्नवी परमाकृष्टा महात्रिपुरसुन्दरी श्रीविद्या परमविद्या चण्डिका वैरिमर्दिनी दुर्गा शिवा घोरा चण्डहस्ता प्रचण्डिका माहेशी बगला देवी भैरवी चण्डविक्रमा प्रमैतैर्भूषिता कृष्णा चामुण्डा मुण्डमर्दिनी रणखण्डा चन्द्रघण्टा रणे रामवरप्रदा महाराणी भद्रकाली च शिवा घोरभयानका विष्णुप्रिया महामाया नन्दगृहोद्भवा मङ्गला जननी चण्डी महाक्रुद्धा भयङ्करी विमला भैरवी निद्रा जातिरूपा मनोहरा तृष्णा निद्रा क्षुधा माया शक्तिर्माया मनोहरा तस्यै देवे नमो यावै सर्वरूपेण संस्थिता नमस्तस्यै नमो नमः। इमं चण्डी जगद्धात्रीं ब्राह्मणस्तु सदा पठेत् नान्यस्तु सम्पठेत् देवी पठने ब्रह्मः भवेत्। यः शृणोति धरायां च मुच्यते सर्वपातकैः ब्रह्महत्या च गोहत्या श्रीवधोद्भवपातकं श्वश्रुगमनपापं च कन्यागमनपातकं तत्सर्वं पातकं दुर्गे मातुर्गमनपातकं सुतश्रीगमनं चैव यद्यत् पापं प्रजायते परदारकृतं पापं तत्क्षणादेव नश्यति। जन्म जन्मान्तरात् पाप दुर्हत्यादिपातकान् मुच्यते देवी गुरुपत्री सुसङ्गमात् मनसा वचसा पापं यत्पापं ब्रह्महिंसने मिथ्याजन्यं च यत्पापं तत्पापं नश्यति क्षणात्। श्रवणं पठनं चैव यः करोति धरातले स धन्यश्च कृतार्थश्च राजाधिपो भवेत्। रविवारे यदा चण्डी पठेदागमसम्मतां नवावृत्तिफलं तस्य जायते नात्र संशयः। सोमवारे यदा चण्डी पठेद्यस्तु समाहितः सहस्रवृत्तिपाठस्य फलं जानीहि सुव्रत। कुजवारे जगद्वत्ति पठेदागमसम्मतां शतावृत्तिफलं तस्य बुधे लक्षफलं ध्रुवं। गुरौ यदि महामाये लक्षयुग्मफलं ध्रुवं शुक्रे देवी जगद्धात्री चण्डी पाठेन शाङ्करी ज्ञेयं तुल्यफलं दुर्गे यदि चण्डी समाहितः शनिवारे जगद्धात्री कोट्यावृत्तिफलं ध्रुवम्। अत एव महेशानि यो वै चण्डी समभ्ययेत् स सद्यश्च कृतार्थः स्याद्राजाधिपो भवेत्। आरोग्यं विजयं सौख्यं वस्त्ररत्नप्रवालकं पठन्नाश्रवणात् चैव जायते नात्र संशयः। धनं धान्यं प्रवालं च वस्त्रं रत्नविभूषणं चण्डीश्रवणमात्रेण कुर्यात् सर्वं महेश्वरी। यः करिष्यत्वविज्ञा रुद्रयामालचण्डिकां पापैरैतैः समायुक्तो रौरवं नरकं व्रजेत्। अश्रद्धया च कुर्वन्ति ते च पातकिनो नरः रौरवं नरकं कुण्डं कृमिकुण्डं मलस्य वै शुक्रस्य कुण्डं श्रीकुण्डं यान्ति ते ह्यचिरेण वै। ततः पितृगणैः सार्धं विष्ठाया जायते कृमिः। शृणुदेवी महामाये चण्डीपाठं करोति यः उष्णायां चैव यत्पुण्यं काश्यां विश्वेश्वराग्रतः प्रयागे मण्डने चैव हरिद्वारे हरे गृहे तस्य पुण्यं भवेत् देवी सत्यं दुर्गे रमे शिवे। त्रिगायां त्रिकाश्यां वै यच्च पुण्यं समुत्थितं तच्च पुण्यं न संशयः। अन्यश्च भवानी चोच्यते बधुः बकारस्तु बकारः केवल शिवः। वाणी चैव जगद्धात्री वरारोहे बकारकः
प्रेतवद्येव विश्वेशि बकारः प्रेतवत्सदा आरोग्यं च जयं पुण्यं नाथः सुखविवर्धनं धनं पुत्रं जरारोग्यं कष्टं गलितनाशनम् अर्धाङ्गरोगान्मुच्येत दद्रुरोगाच्च पार्वती सत्यं सत्यं जगद्धात्री महामाये शिवे शिवे चण्डे चण्डि महारावे चण्डिकाव्याधिनाशिनी मन्दे दिने महेशानि विशेषफलदायिनी सर्वदुःखादिमुच्यते भक्त्या चण्डी शृणोति यः ब्राह्मणो हितकारी च पटे नित्यत मानस मङ्गलं मङ्गलं ज्ञेयं मङ्गलं जय मङ्गलं भवेद्विपुत्रपौत्रैश्च कन्यादासादिभिर्युतः तत्त्वज्ञाननिधनकाले निर्वाणमाप्नुयात् मणिदानोद्भवं पुण्यं तुला हिरण्यके तथा चण्डीश्रवणमात्रेण पठनात् ब्राह्मणोऽपि च निर्वाणमेति देवेशि महास्वत्यनेहितः सर्वत्र विजयं याति श्रवणागः दोषतः मुच्यते स जगद्धात्री राजराजाधिपो भवेत् महाचण्डी शिवा घोरा महाभीमा भयानका काञ्चनी कमला विद्यां महारोगविमर्दिनी कृष्णचण्डी घोरचण्डी चण्डी त्रैलोक्यदुर्लभा देवानां दुर्लभा चण्डी रुद्रयामलसम्मता अप्रकाश्या महादेवी प्रिया रावणमर्दिनी मत्स्यप्रिया मंसारता मत्स्यमांसालिप्रिया मदमत्ता महानित्या भूतप्रथम संगता महाभागा महारामा धान्यदा धनरत्नदा वस्त्रदा मणिराज्यादि सदादिविषयवर्धिनी मुक्तिदा सर्वदा चण्डी महापत्तिविनाशिनी इमां चण्डीं पठते मनुष्यः शृणोति भक्त्या परमां शिवस्य चण्डीं दारण्यमतिपुण्ययुक्तां स वै न गच्छोत्परमन्दिरं किल जप्यं मनोरथं दुर्गे तनोति धरणीतले रुद्रचण्डीप्रसादेन किं न सिद्ध्यन्ति भूतले अन्यश्च रुद्यध्येया रुद्ररूपा रुद्राणि रुद्रवल्लभा रुद्रशक्ति रुद्ररूपा रुद्रानन समन्विता शिवचण्डी महाचण्डी शिवप्रेतगणान्विता भैरवी परमा विद्या महाविद्या च षोडशी सुन्दरी परमा पूज्या महात्रिपुरसुन्दरी कृष्णकाली भद्रकाली महाकालविमर्दिनी कृष्णा तृष्णा स्वरूपा सा जगन्मोहनकारिणी अतिमात्रा महालज्जा सर्वमङ्गलदायिनी घोरतन्द्री भीमरूपा भीमा देवी मनोहरा मंगला बगला सिद्धिदायिनी सर्वदा शिवा स्मृतिरूपा कीर्तिरूपा योगीन्द्रैरपि सेविता भयानका महादेवी भयदुःखविनाशिनी चण्डिका शक्तिहस्ता च कौमारी सर्वकामदा वाराही च वराहास्या इन्द्राणी शक्रपूजिता महेश्वरी महेशस्य महेशगणभूषिता चामुण्डा नारसिंही च नृसिंह पुमर्दिनी सर्वशत्रुप्रशमनी सर्वरोग्यप्रदायिनी इति सत्यं महादेवी सत्यं सत्यं वदाम्यहं नैव शोको नैव रोगो नैव दुःखं भयं तथा आरोग्यं मङ्गलं नित्यं करोति शुभमङ्गलं महेशानि वररोह ब्रवीमि सदिदं वचः अभक्ताय च न दातव्यं मम प्राणादिकं शुभं तव भक्त्या प्रशान्ताय शिवविष्णुप्रियाय च तद्यात् कदाचित् देवेशि सत्यं सत्यं महेश्वरी अनन्तफलमाप्नोति शिवचण्डीप्रसादतः अश्वमेधं वचापेयं राजसूयशतानि च तुष्टा च पितरो देवास्तथा च सर्वदेवताः दुर्गेयं मुन्मयी ज्ञानं रुद्रयामलपुस्तकं मन्त्रमक्षरसंज्ञानं करोत्यपि नराधमः अत एव महेशानि किं वच्चे तव सन्निधौ लम्बोदरादिकंशान्ति पठनाच्च वाणातु यः तत्त्वमस्यादिवाक्येन मुक्तिमाप्नोति दुर्लभाम् इति श्रीरुद्रयामाले देवीश्वरसंवादे श्रीरुद्रचण्डीस्तोत्रम्।